श्रीमहागौरीदेव्यै नमः। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेम। पाटम्बरपरिधानां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तं कपोलां त्रिलोक्यमोहनं कमनीया लावण्यां मृणालचन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदीयनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नाभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेम। पाटम्बरपरिधानां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तं कपोलां त्रिलोक्यमोहनं कमनीया लावण्यां मृणालचन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदीयनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नाभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान्
महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजे। पाटम्बरपरिधानां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तं कपोलां त्रिलोक्यमोहनं कमनीया लावण्यां मृणालचन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदीयनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नाभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजे। पाटम्बरपरिधानां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तं कपोलां त्रिलोक्यमोहनं कमनीया लावण्यां मृणालचन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदीयनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नाभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः।
वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेम् पाटम्बरपरिधानां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनापल्लवाधरां कान्तं कपोलां त्रिलोक्यमोहनं कमनीयालावण्यां मृणालचन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं सुखशान्तिदात्री धनधान्यप्रदीयनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नाभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेम् पाटम्बरपरिधानां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनापल्लवाधरां कान्तं कपोलां त्रिलोक्यमोहनं कमनीयालावण्यां मृणालचन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं सुखशान्तिदात्री धनधान्यप्रदीयनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नाभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा महागौरी यशस्विनीं
पूर्णेन्दुनिभां गौरीं सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेम। पाटम्बरपरिधानां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तं कपोलां त्रिलोक्यमोहनं कमनीया लावण्यां मृणालचन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदीयनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नाभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेम। पाटम्बरपरिधानां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तं कपोलां त्रिलोक्यमोहनं कमनीया लावण्यां मृणालचन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदीयनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नाभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा गौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेम।
पाटम्बरपरिधानां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तं कपोलां त्रिलोक्यमोहनं कमनीया लावण्यां मृणालचन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं सुखशान्तिदात्री धनधान्यप्रदीयनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नाभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो।